एवं गुणगण विशेष विशिष्टायां शुभ पुण्यातीत ममाळे नक्षत्र पद्मिनेय तेषां शुभेकाशबल कुमारकस्य धनुराशौ जातस्य दक्षर्माणं सकुटुम्बानां सकलक्षेमस्थैर्य विजयेष्वाभय ऐश्वर्यारोग्येश्वरः गणेश चतुर्थी प्रयुक्त परिवार सहित श्री महादेवता प्रत्यर्थे रंगपूजा किंच करिष्ये वस्तु कर्म कारय भुवन शक्ति सांग सायुध सभान परिवार सर्वालंकार श्री हनुमान श्री महादेव परिवार ही तस्मिन् पुस्तिका मध्यत्र गच्छा गच्छा वाहिष्ये अवाहितो भव संस्थापितो भव सन्निहितो भव सन्निरुद्धो भव वकुंठितो भव मृत्युग्रणो भव व्याप्तो भव सुप्रसन्नो भव क्षमस्व सान्निधो ओम आं ह्रीं करुण्यारालाभाषा शतं स्व परिवार स्थित श्री महादेवताभ्यो प्राणेय प्राण जीव स्थित सर्व इंद्रियाणि हस्तानि प्रत्यप्तेज वायुराकाश जिह्वाग्राणवाक्पाणिपादवायोपस्थ वचन दान वीरण विसर्जन वृद्धि चित्तंकार ज्ञानातंत्रात्मे विमागत्य सुगम चिरंतिष्ठन्तु स्व
मापुष्टाम्यो वाजयतेन औषधीर्वायमता पूजनीयताचना पंचयोरावृमे गातुं यज्ञाय शुद्धोदक स्नानं समर्पयामि गन्धद्वारान्धरादशां तिष्ठां ग्रीष्णीमेश्वरीं सर्वभूतानां तामेवापक्वये श्रम तमुद्रगौतवृन्दृष्णोच्युतायने देवरायणे दुर्वारों दुष्णेर्दाश्च पुनरेकाणि समुद्रस्य ग्रामे पुष्पाणि समर्पयामि यज्ञोपवीतं रमं पवित्रं प्रजापतेर्य सहजं पुरस्तात् आयुष्यमुग्रमृतं च शुभ्रं यज्ञोपवीतं यज्ञोपवीतं समर्पयामि ओम शुभकार्मा एकदन्तार्मा कपिलार्मा गजगणकार्मा लंबोदरार्मा विकटार्मा विघ्नराजार्मा गणान्पार्मा धूम्रकेतुर्मा गणाध्यक्षार्मा बालचंद्रार्मा गजाननार्मा वरमोषिकवानार्मा सिद्धिप्रदायकार्मा हिरंभार्मा धुण्डिराजार्मा शूर्पकर्णार्मा गजवक्त्रार्मा गौरीतनयार्मा मोदकप्रियार्मा विघ्ननिवारक श्रीमन्महागणपतये नमः प्रतिवात्मेर्मा गन्धममाकाशात्मनं पुष्पम्यं वायुवात्मेर्मा धूपं समाग्रेय सर्वदेवानां धूपोऽयं प्रदर्शितां ज्योतिषुक्लचदेश देवानां तन्द्रया प्रभाकरो मा तेज दीपोऽयं प्रदर्शितां धूपमाग्रापयामि दीपं दर्शयामि श्रीमन्महागणपतिर्देवता ओम गणान्त्वा गणपतिगुं हवामहे कामेश्वरो वै श्रवणो दधातु कुबेराज वै श्रवणाय महाराजाय नमः पर्याप्य अनन्तराजाय सर्वस्तोमोतिरात्र उत्तमहर्भवति सर्वस्याप्ये सर्वसरित्ये सर्वमेव तेन आप्नोति सर्वं चेत् ಹುಟ್ಟಿರ್ತಕ್ಕಂಥ ಪರಿವಾರಸಿತವಾದಂಥ ರಂಗಪೂಜೆ ಪ್ರಥಮ ವಂದಿತನಾದಂಥ ಮಹಾಗಣಪತಿಗೆ ಗಣಗಳ ಪತಿಯಾದಂಥ ತಾನಿ ತಾನಿ ಮನಶ್ಯಂತೆ ಪ್ರದಕ್ಷಿಣಂ ಪದೇ ಪದೇ ಪಾಪೋಹಂ ಪಾಪಕರ್ಮಾಣಂ ಅನ್ಯಥಾ ಶರಣಾರ್ಥೇ ತ್ವಮೇವ ಶರಣಂ ತಸ್ಮಾತ್ ಕಾರುಣ್ಯ ಭಾವರಕ್ಷ ಗಣನಾಯಕ ಛಾಯಾಮಿ ಧ್ಯಾನಂ ಸತ್ಯಾಂ ಭಾವಾಯಂ ಆತ್ಮನ ಕಾರ್ಯೋ नक्षत्र तेषां श्वेकाशोद्दिश्य आचमन्दिरे आचार्येण आचरित रङ्गपूजाक्रमणं सरणिरक् विघ्ननिवारक श्रीमन्महादेवतापर्यन्तं कायेन वाचा मनसेन्द्रियैर्बुद्ध्यात्मना वा तत्सधर्मात्मनं भवतु धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः शतमानं भवति शतायु पुरुषश्शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति भक्तिर्पुटन्ता ಸೇವೆ ಮಹಾಗಣಪತಿ ಸ್ವೀಕಾರ ಮಾಡಿಕೊಂಡು ದಂಪತಿಗಳಿಗೆ ಇನ್ನೂ ಹೆಚ್ಚಿನ ಭಕ್ತಿಯನ್ನು ಶಕ್ತಿಯನ್ನು ಅನುಗ್ರಹ ಮಾಡಿಕೊಂಡು ದೀರ್ಘವಾದಂಥ ಆಯುರಾರೋಗ್ಯ ಭಾಗ್ಯ ಮಾಡ್ತಕ್ಕಂಥ ವ್ಯಕ್ತಿ ಕೆಲಸ ಕಾರ್ಯಗಳು ದಿನದಿಂದ ದಿನ ಶತಮಾನಂ ಭವತಿ ಶತಾಯು ಪುರುಷಶ್ಶತೇಂದ್ರಿಯ ದೀರ್ಘಾಯುಷ